ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम्। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यास विशाल बुद्धे पुल्लारविन्दाय पत्रनेत्रा येन त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमय प्रदीपः प्रपन्न पारिजाताय स्तोत्रवैत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोण तटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वह्नि कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी सोत्तीर्ण खलु पाण्डवैरणनदी कैवर्तक केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधना बोधितं लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयात् भारत पङ्कज कलिमलं प्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिम् कृपा तमहौ वन्दे परमानन्दमाधवम् कृपा तमहा वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतेः पुमान् विष्णुः पदमवाप्नोति विष्णुः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसा जलस्नानं दिने दिने सुकृद्गीताम्बसि स्नानं संसारमलनाशनं।
गीता सुगीता कर्तव्यं किमन्यैष शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मादिविनिसृता भारतमृत भारतामृतसर्वस्वं विष्णुर्वक्त्रादिविनिसृतं गीता गन्धोदकं पीत्वा पुनर्जन्मं न जन्मा न विद्यते. So सर्वोपनिषदौ गावः दुग्धा गोपालनन्दनः पार्थो वत्सत्सुधीर्भोक्ता दुग्धं गीतामृतं महत्. एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्मापेकन्तस्य देवस्य सेवा. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्. यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः. इति गीताध्यानं सम्पूर्णम्. ॐ श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन विषाद योगः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैवं किमकुर्वत् सञ्जय. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूढन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्. पश्यैतान् पाण्डुपुत्राणाम् आचार्यमहतीं च मूं यूढन् द्रुपदपुत्रेणां तव शिष्येन धीमता. अत्र शूरा महेश्वासाः भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः चेकितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्वक्तजीविताः नानाशस्त्रसप्रहरणाय सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं
फलं भीष्माभिरक्षितं पर्याप्तं त्वदमेतेषां पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादौ विनिद्योचैः शङ्कन् दद्मो प्रतापवान् ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तं तुमुलोऽभवत् ततः श्वेतैर्हहैर्युक्ते महति स्यान्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्कौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौड्रं दद्मो महाशङ्कं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासाः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्कान् दद्मुः पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्पृथ्वी चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रन् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता यावदेता निरीक्षेऽहं युद्ध्युकामना व्यवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान्
वेक्षेऽहं य य एत्र य य एत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रय युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवम् उक्तो ऋषिकेशः गुडाकेशान् भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् आवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थ पृथ्वीनत पितामहान् आचार्यन् मातुलान् भ्रातान् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वबन्धून् व्यवस्थितान् कृपया परयाविष्टः विषीदन्नदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्रते हस्त्वा त्वक्चैव परिदह्यते न चे शक्नोम्यवस्थितानो भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो नुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितान्नः राज्यं भोगास् सुखानि च त इमे वस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहः मातुलः श्वशुराः पौत्राः शाल्यः सम्बन्धि नस्तथा एतान् हन्तुमिच्छामि नोऽपि मधुसूदन अपि तैलोक्य राज्यस्य हेतोत् किन्नु महीकृते
यथार्थराष्ट्रान्नः का प्रीतिः स्याजनार्दन पापमेवाश्रयेदस्मान् अत्वैतानतायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेतेन न पश्यन्ति लोभोपहत चेतसः कृतं दोषं मित्रद्रोहे च पातकम् मस्माभिः पापदस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्राप्स्यद्भिः प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनाः धर्मे नष्टे कुलकृत्स्नम् अधर्मोऽभिभवत्युत अधर्मोऽभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतै कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्रय शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरका नियतौ वासः भवति यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यता यदि माम प्रतीकाराम् अशास्त्रं शास्त्रपाणयः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्तार्जुन संख्ये रथोपस्थ उपाविशात् वसृजै शशरं चापं शोकस्व विघ्नमानसः ॐ
तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुननिषादयोगो नाम प्रथमोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तथा कृपयाविष्टन् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यं मास्मागमः पार्थ नैतत्त्वयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्वक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हार्वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेमा यदि वा न जयेयुः। यानेन हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसमूढचेताः। यच्छ्रेयस्या निश्चितं ब्रूहि तन्मे शिष्यस्तेऽयं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापुनुद्यात्। यच्चोकमुच्चोषणमिन्द्रियाणा भूमा वसपत्न मृद्धम् राज्यं सुराणानपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हि ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। श्रीभगवानुवाच अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूंश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारै यौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापाहिनो नित्यः तांसि
तांस्ति तिक्षस्व भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषार्षभ समदुःख सुखं धीरं समदुःख सुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अन्तवन्तमिमे देहाः नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य युध्यस्व भारत य एनौ वेति हन्तारम् यश्चैनं मन्यते हतम् उभौ तो न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नियतः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येनमजमव्ययं कथं सा पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नावानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोष्यति मारुताः अच्छेद्योऽयमदायोऽयम् अक्लेदोषोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवौ विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यौ वा मन्यते मृतं तथापि त्वां महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र क परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः
आश्चर्यवच्चैनमन्य शृणोति श्रुत्वापेनव वेद न चैव कश्चित्। देहि नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मेऽपि चावेक्ष न विकम्पितुमर्हसि। धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम्। अथ चेतत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि। ततः सर्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्। संभावितस्य चाकीर्तिः मरणादत्तिरिच्यते। भयाद्रणादुपरन्तं मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। आवाप्य बाधांश्च बहून् वदिष्यन्ति तवाहिताः। निन्दन्तस्त्व सामर्थ्यं ततो दुःखतरन्नु किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। येषां ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रमणो नाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः एकाः कुरु नन्दन। बहुशाखायनान् यनान्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पिता वाचं प्रवदन्त्य विपश्चितः। वेदवादरताः पार्थ ज्ञानदस्तीति वादिनः।
कामात्मानस्वर्गपराः जन्म कर्म फलप्रदान् क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येव अधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयो समो भूत्वा समत्वै योग उच्यते दूरेण हयवरं कर्म बुद्धियोगात् धनञ्जय बुद्ध्यो शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्य नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्यास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्ततस्य केशव स्थितधी किं प्रभाषे किमासीत् व्रजते किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधाः स्थितधीर्मुनिरुच्यते यः सर्वत्रान्विस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते
यततोऽपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायते विषयान् पुंसः सङ्गस्तेषु पजायते संगा संजयते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् विभ्रमः स्मृति स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषे वियुक्तैस्तु विषयान् इन्द्रियाश्चरन् विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशुः बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य नाचायुक्तस्य भावना न छाभवायतः शान्तिः अशान्त्यस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञा वायुर्नामिव वाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यान्तन् जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामान्यं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति येषां ब्राह्मी स्थितः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा कालेऽपि ब्रह्मनिर्वाणमुच्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकौ वद निश्चित्य येन श्रेयो हमाप्नुयाम्। श्रीभगवानुवाच
लोकोऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणां मनारम्भात् नैष्कर्म्यं पुरुषोष्णुते न ये संन्यास न च संन्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते यवः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस् उच्यते यस्त्विन्द्रियाणि मनसा नियम्याश्भतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते नित्यं कुरु कर्मत्वं कर्मजं ज्याययो ह्यकर्मणः शरीरयात्रापि च ते न प्रसीद एत कर्मणः यज्ञार्था कर्मणोऽन्यत् लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञः प्रजाः सृष्ट्वा पुरुवाच प्रजापतिः अनेन प्रसविष्यद्वम् एषवोस्त्विष्ट कामधुक् देवान् भावयतो तेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यः यो भुङ्क्ते स्तेन एव सः यज्ञशिष्टाशीनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भञ्जते ते त्वदं पापाः ये पचन्त्यात्मकारणात् अन्नाद्भवति भूतानि पर्जन्य अन्नसम्भवः
यज्ञाद् भवति पर्जन्यः यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भव विधिः ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगत ब्रह्म नित्यै यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं वर्तयतीह यः आघायुरिन्द्रिया रामः मोघं पार्थ स जीवति यस्त्वात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्ये च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मात् सवक्तः कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मण्येव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन्त सम्पश्यन् कर्तुमर्हसि यद्यादाचरति श्रेष्ठः तत्तद्देवेतरो जनः सत्यप्रमाणं कुरुते लोकोस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं तेषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्ते एव च कर्मणि यदि हैन वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्यः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः नानुकुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसः यतथा कुर्वन्ति भारत विविधांस् तथा सक्तः चिकीर्षुर्लोके चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां
जोष जोष एतः सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्तोऽहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तानुकृत्स्न विदो मन्दान् कृत्स्न विन्न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः। एत्वे तदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम्। सर्वज्ञानविमूढांस्तान् विद्धि नष्टान्यचेतसः। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृत्यै यान्ति भूतानि निग्रह किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुतिष्ठितात्। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तायां पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणः समुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम्। धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनाधमावृतम्। आवृत्तं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः याधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते
विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मात्त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पापमान् प्रजहीयेनं ज्ञानविज्ञाननाशनम् एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु।